పితృస్తోత్రం శ్రీ రుచికృతం ఈ పితృస్తోత్రము దేవతలను ప్రసన్నం చేసుకోవడానికి మరియు వారి ఆశీస్సులు పొందడానికి ఒక ఉత్తమమైన సాధనంగా భావిస్తారు ఈ స్తోత్రము గరుడ పురాణంలోని ఎనభై తొమ్మిదవ అధ్యాయంలో రుచి అనే మహర్షి ద్వారా చెప్పబడినది रुचिरुवाच अर्चितानामूर्तानां पितॄणां दीप्ततेजसां नमस्यामि स दातेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनाञ्च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्याम्यहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणाञ्च वायुवज्ञोर्नभस्तथा द्यावापृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनेतॄंश्च सर्वलोकनमस्कृतान् अक्षय्यस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयं नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निसोममयं विश्वं यत एतदशेषतः ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वदा स्वधा भुजः श्री श्रीगरुडपुराणे ऊननवतितमोऽध्याये रुचिकृतपितृस्तोत्रम्